ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 29 पाठः अथवा 39 पाठः प्रवृत्तः। अस्मिन् पाठे धून्यकम्पने इति धातुः पठितः। नाम अस्य तत्र नुगागमः केषाञ्चन मते न भवति इति मतं पुरस्कृत्यापि धातोः तत्र धावयति धावयतः धावयन्ति इत्यादीनि रूपाणि अपि अस्माभिः तत्र दृष्टानि। ततः कविरहस्यग्रन्थस्य एकः श्लोकः धूयधातोः विषये पठितः। नाम तत्र विविधैः प्रयोगैः तत्र बहुविकरणसत्त्वम् अस्य धातोः प्रतिपादितं वर्तते। नाम अयं स्वादिगणे अपि अस्ति, तत्र तुदादिगणे अपि अस्ति, क्रियादिगणे अपि अस्ति, णिच् प्रकरणे अपि अस्ति इति णिच् प्रकरणे नाम चुरादिगणे अपि अस्ति इति तत्र उक्तं। श्लोकः च इत्थं पठितः। धुनोति चम्पकवनानि धुनोत्यशोकं च्यूतं धुनाति धुवति स्फुटितातिमुक्तं वायुर्विधूनयति चम्पकपुष्परेणून् यत्कानने धवति चन्दनमञ्जरीश्च इति। तदनन्तरं प्रियतर्पणे शन्थग्रन्थसन्दर्भे आप्लुलम्भने एते अन्येपि धातवः तत्र अस्माभिः पठिताः। गतपाठस्य अन्ते अथवा गतपाठे व्याख्यायाः पङ्क्तयः इत्थं प्रवृत्ताः। धुवति स्फुटितेति शविकरणस्य रूपं शस्य ङित्वात् गुणाभावे उवङ्। प्रियतर्पणे प्रीणयतीति धूयप्रियोः इति वार्तिकान् नुगिति भावः हरदत्तेति अन्येन भाष्यासम्मतत्वं सूचितम् अनेन। अस्तु इति एतावान् विषयः अस्माकं क्रमे तत्र प्रवृत्तः। अयञ्च अस्मत्क्रमे तत्र ऊनचत्वारिंशः पाठः गतपाठः प्रवृत्तः। अधुना अस्माकं क्रमे चुरादिप्रकरणस्यास्य चत्वारिंशत्तमो वा पाठः आरब्धः भवति। तत्र अग्रे धातुः पठनीयः वर्तते। तनुषद्धोपकरणयोः इति। श्रद्धार्थे उपकरणार्थे च अयं धातुः भवति। तत्र कथयति उपसर्गाच्च दैर्घ्ये। नाम उपसर्गः यदि यत्र प्रयुक्तः भवति तदा दैर्घ्यार्थे भवति। अस्तु, दीर्घार्थे चर्चाम् अस्तु चर्चां सिद्धान्तमादौ सर्वं पठामः। ततः अत्र रूपाणि कथयिष्यामः। कथयति उपसर्गात् दैर्घ्ये। व्याख्याता तत्र कथयति दैर्घ्ये तु उपसर्गादनुपसर्गाच्च परः तनुधातुः आधृषीयः वेदितव्यः इत्यर्थः। श्रद्धोपकरणयोस्तु अनुपसर्गादेव इत्यर्थः। अनुपसर्गादेव इति भावः इति। उपसर्गाच्च परः तनुधातुः आधृषीयः इति कथयति। नाम परः नाम धातुक्रमे परः वा अथवा कस्य परत्वम् अत्र विवक्षितं वर्तते। उपसर्गात् परः। अस्तु सम्यक्। पुनः पङ्क्तिं पठामः। दैर्घ्ये तु उपसर्गात् अनुपसर्गात् परः अनुपसर्गाच्च परः तनुधातुः आधृषीयः वेदितव्यः इत्यर्थः। नाम इति तत्र अर्थः उच्यते। एवं खलु। ततः च परं श्रद्धोपकरणयोः तु
अनुपसर्गादेवेति भावः श्रद्धार्थे अनुपकरणार्थे च श्रद्धार्थे अनुपकरणार्थे तु अयं धातुः अनुपसर्गादेव भवति नाम अनुपसर्गः नाम तत्र उपसर्गस्य अपेक्षा न भवति इत्युच्यते एवं खलु तद् मूलेपि स्पष्टमेव अस्ति नाम उपसर्गाच्च दैर्घ्ये इति उपसर्गः यदा प्रयुज्यते तद् दैर्घ्यार्थः भवति तदभावे तु उपसर्गाभावे तु श्रद्धार्थः उपकरणार्थः च भवति इति भावः अस्तु णिचः पक्षे तानयति इति रूपं दत्तम् उपसर्गपक्षे वितानयति इति दत्तम् आधृषीयत्वात् णिज्विकल्पः अतः तनति इति रूपं दत्तम् उपसर्गत्वेन वितनति इति च रूपं प्रदत्तं वर्तते समीचीनम् अत्र वयं लटि परस्मैपदपक्षे णिचि रूपाणि कथयामः तत्र तानयति तानयतः तानयन्ति तानयसि तानयथः तानयथ तानयामि तानयावः तानयामः आत्मनेपदपक्षे तानयते तानयते तानयन्ते तानयसे तानयथे तानयध्वे तानये तानयावहे तानयामहे ततः लिटि परस्मैपदपक्षे तानयाञ्चकार तानयाञ्चक्रुतुः तानयाञ्चक्रुः तानयाञ्चकर्थ तानयाञ्चक्रुतुः तानयाञ्चक्र तानयाञ्चकार तानयाञ्चक्र तानयाञ्चकृव तानयाञ्चकृम लिटि भुवि तानयां बभूव तानयां बभूवतुः तानयां बभूवुः तानयां बभूविथ तानयां बभूवथुः तानयां बभूव तानयां बभूव तानयां बभूविव तानयां बभूविम असिलिटि तानयामास तानयामासतुः तानयामासुः तानयामासिथ तानयामासथुः तानयामास तानयामास तानयामासिव तानयामासिम ततः आत्मनेपदपक्षे तानयाञ्चक्रे तानयाञ्चक्राते तानयाञ्चक्रिरे तानयाञ्चकृषे तानयाञ्चक्राथे तानयाञ्चकृड्वे तानयाञ्चक्रे तानयाञ्चकृवहे तानयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे तानयिता तानयितारौ तानयितारः तानयितासि तानयितास्थः तानयितास्थ तानयितास्मि तानयितास्वः तानयितास्मः आत्मनेपदपक्षे तानयिता तानयितारौ तानयितारः तानयितासे तानयितासाथे तानयिताध्वे तानयिताहे तानयितास्वहे तानयितास्महे ततः लृटि परस्मैपदपक्षे तानयिष्यति तानयिष्यतः तानयिष्यन्ति तानयिष्यसि तानयिष्यथः तानयिष्यथ तानयिष्यामि तानयिष्यावः तानयिष्यामः आत्मनेपदपक्षे तानयिष्यते तानयिष्येते तानयिष्यन्ते तानयिष्यसे तानयिष्येथे तानयिष्यध्वे तानयिष्ये तानयिष्यावहे तानयिष्यामहे ततः लोटि परस्मैपदपक्षे तानयतु तानयतात् तानयतां तानयन्तु तानय तानयतात् तानयतं तानयत तानयानि तानयाव तानयाम आत्मनेपदपक्षे तानयतां तानयेतां तानयन्तां तानयस्व तानयेथां तानयध्वं तानयै तानयावहै तानयामहै ततः लङि परस्मैपदपक्षे अतानयत् अतानयताम् अतानयन् अतानयः अतानयतम् अतानयत अतानयम् अतानयाव अतानयाम आत्मनेपदपक्षे अतानयत अतानयेताम् अतानयन्त अतानयथाः अतानयेथाम् अतानयध्वम् अतानये अतानयावहि अतानयामहि ततः विधिलिङि परस्मैपदपक्षे तानयेत् तानयेतां तानयेयुः तानयेः तानयेतं तानयेत तानयेयं तानयेव तानयेम आत्मनेपदपक्षे तानयेत तानयेयातां तानयेरन् तानयेथाः तानयेयाथां तानयेध्वं तानयेय तानयेवहि तानयेमहि ततः आशिलिङि परस्मैपदपक्षे तान्यात् तान्यास्तां तान्यासुः तान्याः तान्यास्तं तान्यास्त तान्यासं तान्यास्व तान्यास्म आत्मनेपदपक्षे तानयीषीष्ट तानयीषीयास्तां तानयीषीरन् तानयीषीष्ठाः तानयीषीयास्थां तानयीषीध्वं तानयीषीय तानयीषीवहि तानयीषीमहि ततः लुङि परस्मैपदपक्षे अतीतनत् अतीतनताम् अतीतनन्त अतीतनथाः अतीतनेथां नैव अतीतनः अतीतनतम् अतीतनत अतीतनम् अतीतनाव अतीतनाम आत्मनेपदपक्षे अतीतनत अतीतनेताम् अतीतनन्त अतीतनथाः अतीतनेथाम् अतीतनध्वम् अतीतने अतीतनावहि अतीतनामहि ततः लृङि परस्मैपदपक्षे अतानयिष्यत् अतानयिष्यताम् अतानयिष्यन् अतानयिष्यः अतानयिष्यतम् अतानयिष्यत अतानयिष्यम् अतानयिष्याव अतानयिष्याम आत्मनेपदपक्षे अतानयिष्यत अतानयिष्येताम् अतानयिष्यन्त अतानयिष्यथाः अतानयिष्येथाम् अतानयिष्यध्वम् अतानयिष्ये अतानयिष्यावहि अतानयिष्यामहि
ततः अग्रे उपसर्गयोगेऽपि रूपं दत्तमस्ति वितानयति एवं खलु। तर्हि तस्य लटि वितानयति वितानयतः वितानयन्ति वितानयसि वितानयथः वितानयथ वितानयामि वितानयावः वितानयामः। आत्मनेपदपक्षे वितानयते वितानयेते वितानयन्ते वितानयसे वितानयेथे वितानयन्ते वितानये वितानयावहे वितानयामहे। लिटि परस्मैपदपक्षे वितानयाञ्चकार वितानयाञ्चक्रतुः वितानयाञ्चक्रुः वितानयाञ्चकर्थ वितानयाञ्चक्रतुः वितानयाञ्चक्र वितानयाञ्चकार वितानयाञ्चक्र वितानयाञ्चकृव वितानयाञ्चकृम। भुवि लिटि वितानयां बभूव वितानयां बभूवतुः वितानयां बभूवुः वितानयां बभूविथ वितानयां बभूवथुः वितानयां बभूव वितानयां बभूव वितानयां बभूविव वितानयां बभूविम। असि लिटि वितानयामास वितानयामासतुः वितानयामासुः वितानयामासिथ वितानयामासथुः वितानयामास वितानयामास वितानयामासिव वितानयामासिम। आत्मनेपदपक्षे वितानयाञ्चक्रे वितानयाञ्चक्राते वितानयाञ्चक्रिरे वितानयाञ्चकृषे वितानयाञ्चक्राथे वितानयाञ्चकृढ्वे वितानयाञ्चक्रे वितानयाञ्चकृवहे वितानयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे वितानयिता वितानयितारो वितानयितारः वितानयितासि वितानयितास्थः वितानयितास्थ वितानयितास्मि वितानयितास्वः वितानयितास्मः। आत्मनेपदपक्षे वितानयते वितानयिता वितानयितारो वितानयितारः वितानयितासे वितानयितासाथे वितानयिताद्वे वितानयिताहे वितानयितास्वहे वितानयितास्महे। तृटि परस्मैपदपक्षे वितानयिष्यति वितानयिष्यतः वितानयिष्यन्ति वितानयिष्यसि वितानयिष्यथः वितानयिष्यथ वितानयिष्यामि वितानयिष्यावः वितानयिष्यामः। आत्मनेपदपक्षे वितानयिष्यते वितानयिष्येते वितानयिष्यन्ते वितानयिष्यसे वितानयिष्येथे वितानयिष्यद्भे वितानयिष्ये वितानयिष्यावहे वितानयिष्यामहे। ततः लोटि परस्मैपदपक्षे वितानयतु वितानयतात् वितानयतां वितानयन्तु वितानय वितानयतात् वितानयतं वितानयत वितानयानि वितानयाव वितानयाम। आत्मनेपदपक्षे वितानयतां वितानयेतां वितानयन्तां वितानयस्व वितानयेथां वितानयध्वं वितानये वितानयै वितानयावहै वितानयामहै। ततः लङि परस्मैपदपक्षे व्यतानयत् व्यतानयतां व्यतानयन् व्यतानयः व्यतानयतं व्यतानयत व्यतानयं व्यतानयाव व्यतानयाम। आत्मनेपदपक्षे व्यतानयता व्यतानयेतां व्यतानयन्त व्यतानयथाः व्यतानयेथां व्यतानयध्वं व्यतानये व्यतानयावहि व्यतानयामहि। ततः विधिः परस्मैपदपक्षे वितानयेत् वितानयेतां वितानयेयुः वितानयेः वितानयेतं वितानयेत वितानयेयं वितानयेव वितानयेम। आत्मनेपदपक्षे वितानयेत वितानयेयातां वितानयेयुः वितानयेरन् वितानयेथाः वितानयेयाथां वितानयेध्वं वितानयेय वितानयेवहि वितानयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे वितान्यात् वितान्यास्तां वितान्यासुः वितान्याः वितान्यासुः वितान्याः वितान्याः वितान्यास्तं वितान्यास्त वितान्यासं वितान्यास्व वितान्यास्म। आत्मनेपदपक्षे वितानयिषीष्ट वितानयिषीयास्तां वितानयिषीरन् वितानयिषीष्ठाः वितानयिषीयास्तां वितानयिषीढ्वं वितानयिषीय वितानयिषीवहि वितानयिषीमहि। ततः लुङि परस्मैपदपक्षे व्यतीतनत् व्यतीतनतां व्यतीतनन् व्यतीतनः व्यतीतनतं व्यतीतनत व्यतीतनं व्यतीतनाव व्यतीतनाम। आत्मनेपदपक्षे व्यतीतनत व्यतीतनेतां व्यतीतनन्त व्यतीतनथाः व्यतीतनेथां व्यतीतनध्वं व्यतीतने व्यतीतनावहि व्यतीतनामहि। ततः लृङि परस्मैपदपक्षे व्यतानयिष्यत् व्यतानयिष्यतां व्यतानयिष्यन् व्यतानयिष्यः व्यतानयिष्यतं व्यतानयिष्यत व्यतानयिष्यं व्यतानयिष्याव व्यतानयिष्याम। आत्मनेपदपक्षे व्यतानयिष्यत व्यतानयिष्येतां व्यतानयिष्यन्त व्यतानयिष्यथाः व्यतानयिष्येथां व्यतानयिष्यध्वं व्यतानयिष्ये व्यतानयिष्यावहि व्यतानयिष्यामहि। ततः णिजभावपक्षे लटि तनति तनतः तनन्ति तनसि तनतः तनथ तनानि तनामि तनावः तनामः। लिटि तेन तुः तेनुः तेनित् नैव कथं
ततान एवम् एत्वाभ्यासलोपो समर्थव्यौ ततान तेन तुः तेनुः तेनिथ तेन तुः तेन ततान ततन तेनिव तेनिम सम्यक्। ततः लुटि तनिता तनितारौ तनितारः तनितासि तनितास्थः तनितास्ततनितास्मि तनितास्वः तनितास्मः लृटि तनिष्यति तनिष्यतः तनिष्यन्ति तनिष्यसि तनिष्यथः तनिष्यथः तनिष्यामि तनिष्यावः तनिष्यामः लोटि तनतु तनतात् तनतान् तनन्तु तनतनतात् तनतं तनततनानि तनावतनामा लङि अतनत् अतनताम् अतनन् अतनः अतनतम् अतनता अतनम् अतनाव अतनामा विधिलिङि तनेत् तनेतां तनेयुः तनेः तनेतं तनेत तनेयं तनेव तनेव आशीर्लिङि तन्यात् तन्यास्तां तन्यासुः तन्याः तन्यास्तं तन्यास्ता तन्यासं तन्यास्व तन्यास्म लुङि अतानीत् अतानिष्टाम् अतानिषुः अतानीः अतानिष्टम् अतानिष्ट अतानिषम् अतानिष्व अतानिष्म अतोहलादिर्लघो इति कृत्वा ह्रस्वपक्षे लघुत्वपक्षे अतनीत् अतनीताम् अतनीत् अतनिष्टम् अतनिषुः अतनीः अतनिष्टम् अतनिष्ट अतनिषम् अतनिष्व अतनिष्म लृङि अतनिष्यत् अतनिष्यतम् अतनिष्यत अतनिष्यत् अतनिष्यत् अतनिष्यतम् अतनिष्यन् अतनिष्यः नैव अतनिष्यत् अतनिष्यताम् अतनिष्यन् अतनिष्यः अतनिष्यतम् अतनिष्यत अतनिष्यम् अतनिष्याव अतनिष्याम ततः लटि नाम वि उपसर्गपूर्वकतया लटि वितनति वितनतः वितनन्ति वितनसि वितनथः वितनथ वितनामि वितनावः वितनामः लिटि विततान वितेनतुः वितेनुः वितेनिथ वितेनथुः वितेन विततान विततन वितेनिव वितेनिम लुटि वितनिता वितनितारौ वितनितारः वितनितासि वितनितास्थः वितनितास्थ वितनितास्मि वितनितास्वः वितनितास्मः लृटि वितनिष्यति वितनिष्यतः वितनिष्यन्ति वितनिष्यसि वितनिष्यथः वितनिष्यथ वितनिष्यामि वितनिष्यावः वितनिष्यामः लोटि वितनतु वितनतात् वितनन्तु वितन वितनतात् वितनतं वितनत वितनानि वितनाव वितनाम लङि व्यतनत् व्यतनतां व्यतनं व्यतनः व्यतनतं व्यतनता व्यतनं व्यतनाव व्यतनाम लिङि वितनेत् वितनेतां वितनेयुः वितनेः वितनेतं वितनेत वितनेयं वितनेव वितनेम आशीर्लिङि वितन्यात् वितन्यास्तां वितन्यासुः वितन्याः वितन्यास्तं वितन्यास्त वितन्यासं वितन्यासो वितन्यास्म लुङि आम् व्यतानीत् व्यतनीत् व्यतान्निष्टां व्यतनिष्टां व्यतानिषुः व्यतनिषुः व्यतानीः व्यतनीः व्यतानिष्टं व्यतनिष्टं व्यतानिष्ट व्यतनिष्ट व्यतानिशं व्यतनिशं व्यतानिष्व व्यतनिष्व व्यतानिष्म व्यतनिष्म लृङि व्यतनिष्यत् व्यतनिष्यतां व्यतनिष्यन् व्यतनिष्यः व्यतनिष्यतं व्यतनिष्यत व्यतनिष्यं व्यतनिष्याव व्यतनिष्याम इति एवमेव सम् इत्यादीनाम् उपसर्गाणां प्रयोगत्वे सत्यपि अस्य धातोः रूपाणि वक्तुं शक्यन्ते। अस्तु अग्रे कथयति चनश्रद्धोपहननयोः इत्येके नाम चन इति धातुः अपि केचित् पठ्यते श्रद्धोपहननयोः नाम श्रद्धार्थे अपि च उपहननार्थे अपि एतं धातुं केचन नाम चन इति धातुमत्र केचन पठन्ति तनु इति तु श्रद्धोपकरणायोः उपसर्गपूर्वकत्वे सति दैर्घ्यार्थे इत्युक्तम्। अस्तु तर्हि अन्येषां मते चन इति धातोः अपि रूपाणि वदामः णिच् पक्षे णिचि उपधः वृद्धौ चानि इति धातुः सिद्धः भवति अतः रूपाणि वदामः लटि परस्मैपदपक्षे चानयति चानयतः चानयन्ति चानयसि चानयथः चानयथ चानयामि चानयावः चानयामः आत्मनेपदपक्षे चानयते चानयते चानयन्ते चानयसे चानयथे चानयद्भ्य चानय चानयावहे चानयामहे लिटि परस्मैपदपक्षे चानयाञ्चकार चानयाञ्चक्रतुः चानयाञ्चक्रुः चानयाञ्चक्रथ चानयाञ्चक्रतुः चानयाञ्चक्र चानयाञ्चकार चानयाञ्चकर चानयाञ्चकृप चानयाञ्चकृम भुविलिटि चानयां बभूव चानयां बभूवतुः चानयां बभूवुः चानयां बभूविथ चानयां बभूवथुः चानयां बभूव चानयां बभूव चानयां बभूविव चानयां बभूविम असिलिटि चानयामास चानयामासतुः चानयामासुः चानयामासिथ चानयामासतुः चानयामास चानयामास चानयामासिव चानयामासिम ततः आत्मनेपदपक्षे चानयाञ्चक्रे चानयाञ्चक्राते चानयाञ्चक्रिरे चानयाञ्चक्रिषे चानयाञ्चक्राथे चानयाञ्चक्रिड्वे
चानयाञ्चक्रे चानयाञ्चक्रुवहे चानयाञ्चक्रुमहे लुटि परस्मैपदपक्षे चानयिता चानयितारौ चानयितारः चानयितासि चानयितास्थः चानयितास्थ चानयितास्मि चानयितास्वः चानयितास्मः आत्मनेपदपक्षे चानयिष्यते चानयिता चानयितारौ चानयितारः चानयितासे चानयितासाथे चानयिताद्वे चानयिताहे चानयितास्वहे चानयितास्महे लृटि परस्मैपदपक्षे चानयिष्यति चानयिष्यतः चानयिष्यन्ति चानयिष्यसि चानयिष्यथः चानयिष्यथ चानयिष्यामि चानयिष्यावः चानयिष्यामः आत्मनेपदपक्षे चानयिष्यते चानयिष्येते चानयिष्यन्ते चानयिष्यसे चानयिष्येथे चानयिष्यद्वे चानयिष्ये चानयिष्यावहे चानयिष्यामहे ततः लोटि परस्मैपदपक्षे चानयतु चानयतात् चानयतां चानयन्तु चानय चानयतात् चानयतं चानयत चानयानि चानयाव चानयाम आत्मनेपदपक्षे चानयतां जानयेतां जानयन्तां जानयस्व जानयेथां जानयद्धं जानयै जानयावहै चानयामहै लुङि परस्मैपदपक्षे अचानयत् अचानयताम् अचानयन् अचानयः अचानयतम् अचानयत अचानयम् अचानयाव अचानयाम आत्मनेपदपक्षे अचानयता अचानयेताम् अचानयन्त अचानयथाः अचानयेथाम् अचानयद्धम् अचानये अचानयावहि अचानयामहि विध्रिङि परस्मैपदपक्षे चानयेत् चानयेतां चानयेयुः चानयेः चानयेतं चानयेत चानयेयं चानयेव चानयेम आत्मनेपदपक्षे चानयेत चानयेयातां चानयेरं चानयेथाः चानयेयाथां चानयेद्धं चानयेय चानयेवहि चानयेमहि ततः आशीलिङि परस्मैपदपक्षे चान्यात् चान्यास्तां चान्यासुः चान्याः चान्यास्तं चान्यास्त चान्यासं चान्यास्व चान्यास्म आत्मनेपदपक्षे चानयीषीष्ठ चानयीषीयास्तां चानयीषीरं चानयीषीष्ठाः चानयीषीयास्तां चानयीषीढ्वं चानयीषीय चानयीषीवहि चानयीषीमहि ततः लुङि परस्मैपदपक्षे अचीचनत् अचीचनताम् अचीचनन् अचीचनः अचीचनतम् अचीचनत अचीचनम् अचीचनाव अचीचनाम आत्मनेपदपक्षे अचीचनत अचीचनेताम् अचीचनन्त अचीचनथाः अचीचनेथाम् अचीचनद्वम् अचीचने अचीचनावहि अचीचनामहि ततः लृङि परस्मैपदपक्षे अचानयिष्यत् अचानयिष्यताम् अचानयिष्यन् अचानयिष्यः अचानयिष्यतम् अचानयिष्यत अचानयिष्यम् अचानयिष्याव अचानयिष्याम आत्मनेपदपक्षे अचानयिष्यत अचानयिष्येताम् अचानयिष्यन्त अचानयिष्यथाः अचानयिष्येथाम् अचानयिष्यद्धम् अचानयिष्ये अचानयिष्यावहि अचानयिष्यामहि ततः लटि परस्मैपदपक्षे चनति चनतः चनन्ति चनसि चनथः चनथ चनामि चनावः चनामः निजभावपक्षे अत्र परस्मैपदे एव रूपाणि भवन्ति निजभावपक्षे लिटि चचान चेनतुः चेनुः चेनिथ चेनथुः चेन चचान चचन चेनिव चेनिम लुटि चनिता चनितारो चनितारः चनितासि चनितास्थः चनितास्थ चनितास्मि चनितास्वः चनितास्मः लृटि लुटि उक्तानि लृटि चनिष्यति चनिष्यतः चनिष्यन्ति चनिष्यसि चनिष्यथः चनिष्यथः चनिष्यामि चनिष्यावः चनिष्यामः लोटि चनतु चनतात् चनतां चनन्तु चनतात् चनतं चनत चनानि चनाव चनाम लङि अचनत् अचनताम् अचनन् अचनः अचनतम् अचनत अचनम् अचनाव अचनाम विध्रिङि चनेत् चनेतान् चनेयुः चनेः चनेतं चनेत चनेयं चनेव चनेम आशीलिङि चन्यात् चन्यास्तां चन्यासुः चन्याः चन्यास्तं चन्यास्थ चन्यासं चन्यास्व चन्यास्म लुङि अचानीत अजानिष्टाम् अचानिषुः अचानीः अचानिष्टम् अचानिष्ठ अचानिषम् अचानिष्व अचानिष्म तत्र ह्रस्वपक्षे अचनीत अचनीत अचनिष्टाम् अचनिषुः अचनीः अचनिष्टम् अचनिष्ठ अचनिषम् अचनिष्व अचनिष्म लृङि अचनिष्यत् अचनिष्यताम् अचनिष्यन् अचनिष्यः अचनिष्यतम् अचनिष्यत अचनिष्यम् अचनिष्याव अचनिष्याम ततः अग्रे धातुः वर्तते वद सन्देशवचने सन्देशवचनार्थकः अयं धातुः वर्तते कथयति स्वरितेत् अयं स्वरितेत् वर्तते अतः निजभावपक्षे आत्मनेपदत्वमपि भवति परस्मैपदत्वमपि भवति अतः तत्र उक्तं वदति वदते इति रूपद्वयम् उक्तमस्ति वादयति इत्युक्तमेव ततः स्वरितेत् इत्युक्त्वा वदति वदते इत्यपि उक्तम् अनुदात्तेत् इत्येके खलु नाम केचन अनुदात्तेतम् एतं कथयन्ति तथा चेत् आत्मनेपदत्वमेव स्यात् अनुदात्तं इति आत्मनेपदम् इत्यनेन निजभावपक्षे इति भावः अस्तु ववदतुः ववदिथ ववदे वद्यात्
इत्यादीनि अन्यानि रूपाणि दत्तानि। ववदतुः नाम अत्र न शसदतवादिगुणानाम् इत्यनेन यत्त्वाभ्यासलोपो न भवति इति भावः। अस्तु अस्तु, रूपाणि वदामः। तत्र इणिचि उपधः वृद्धौ च सत्यां लटिपरस्मैपदपक्षे वादयति वादयतः वादयन्ति वादयसि वादयथः वादयथ वादयामि वादयावः वादयामः आत्मनेपदपक्षे वादयते वादयेते वादयन्ते वादयसे वादयेथे वादयद्भे वादये वादयावहे वादयामहे इति रूपाणि भवति। लिटिपरस्मैपदपक्षे वादयाञ्चकार वादयाञ्चक्रतुः वादयाञ्चक्रुः वादयाञ्चकर्थ वादयाञ्चक्रतुः वादयाञ्चक्र वादयाञ्चकार वादयाञ्चकर वादयाञ्चक्रुः वादयाञ्चकृम भुवि लिटि वादयां बभूव वादयां बभूवतुः वादयां बभूवुः वादयां बभूविथ वादयां बभूवथुः वादयां बभूव वादयां बभूव वादयां बभूविव वादयां बभूविम असि लिटि वादयामास वादयामासतुः वादयामासुः वादयामासिथ वादयामासतुः वादयामास वादयामास वादयामासिव वादयामासिम आत्मनेपदपक्षे वादयाञ्चक्रे वादयाञ्चक्राते वादयाञ्चक्रिरे वादयाञ्चक्रिषे वादयाञ्चक्राथे वादयाञ्चक्रिड्वे वादयाञ्चक्रे वादयाञ्चक्रिवहे वादयाञ्चक्रिमहे लुटिपरस्मैपदपक्षे वादयिता वादयितारु वादयितारः वादयितासि वादयितास्तः वादयितास्थः वादयितास्मे वादयितास्वः वादयितास्मः लुटिपरस्मै लुटि आत्मनेपदपक्षे वादयिता वादयितारौ वादयितारः वादयितासे वादयितासाथे वादयिताद्भे वादयिताहे वादयितास्वहे वादयितास्महे लृटिपरस्मैपदपक्षे वादयिष्यति वादयिष्यतः वादयिष्यन्ति वादयिष्यसि वादयिष्यथः वादयिष्यथ वादयिष्यामि वादयिष्यावः वादयिष्यामः आत्मनेपदपक्षे वादयिष्यते वादयिष्येते वादयिष्यन्ते वादयिष्यसे वादयिष्येथे वादयिष्यद्भे वादयिष्ये वादयिष्यावहे वादयिष्यामहे लोटिपरस्मैपदपक्षे वादयतु वादयतात् वादयतां वादयन्तु वादय वादयतात् वादयतं वादयत वादयानि वादयाव वादयाम आत्मनेपदपक्षे वादयतां वादयेतां वादयन्तां वादयस्व वादयेथां वादयध्वं वादयै वादयावहै वादयामहै ततः लङि परस्मैपदपक्षे अवादयत् अवादयताम् अवादयन् अवादयः अवादयतम् अवादयत अवादयम् अवादयाव अवादयाम आत्मनेपदपक्षे अवादयत अवादयेताम् अवादयन्त अवादयथाः अवादयेथाम् अवादयध्वम् अवादये अवादयावहि अवादयामहि विधिलिङ्गि परस्मैपदपक्षे वादयेत् वादयेतां वादयेयुः वादयेः वादयेतं वादयेत वादयेयं वादयेव वादयेम आत्मनेपदपक्षे वादयेत वादयेयातां वादयेरन् वादयेथाः वादयेयाथां वादयेध्वं वादयेय वादयेवहि वादयेमहि ततः आशीलिङ्गि परस्मैपदपक्षे वाद्यात् वाद्यास्तां वाद्यासुः वाद्याः वाद्यास्तं वाद्यास्तवाद्यासं वाद्यास्व वाद्यास्म आत्मनेपदपक्षे वादयीशीष्ट वादयीषीयास्तां वादयीषीरन् वादयीषीष्ठाः वादयीषीयास्थां वादयीषीढ्वं वादयीषीय वादयीषीवहि वादयीषीमहि ततः लुङि परस्मैपदपक्षे अवीवदत् अवीवदताम् अवीवदन् अवीवदः अवीवदतम् अवीवदत अवीवदम् अवीवदाव अवीवदाम आत्मनेपदपक्षे अवीवदत अवीवदेताम् अवीवदन्त अवीवदथाः अवीवदेथाम् अवीवदध्वम् अवीवदे अवीवदावहि अवीवदामहि ततः लृङि परस्मैपदपक्षे अवादयिष्यत् अवादयिष्यताम् अवादयिष्यन् अवादयिष्यः अवादयिष्यतम् अवादयिष्यत अवादयिष्यन् अवादयिष्याव अवादयिष्याम आत्मनेपदपक्षे अवादयिष्यत अवादयिष्येताम् अवादयिष्यन्त अवादयिष्यथाः अवादयिष्येथाम् अवादयिष्यध्वम् अवादयिष्ये अवादयिष्यावहि अवादयिष्यामहि णिजभावपक्षे स्वरिते तस्ति इत्युक्तम् अतः उभयपदित्वं भवति अन्येषां मते आत्मनेपदित्वमपि नाम अनुदात्तत्वमपि भवति तथापि उभयमतमपि स्वीकृत्य परस्मैपदपक्षे रूपाणि आत्मनेपदपक्षे च रूपाणि उभयथापि लभ्यन्ते एव अतः लटिपरस्मैपदपक्षे वदति वदतः वदन्ति वदसि वदथः वदथ वदामि वदावः वदामः आत्मनेपदपक्षे लटि वदते वदेते वदन्ते वदसे वदेथे वदध्वे वदे वदावहे वदामहे ततः लिटि परस्मैपदपक्षे ववाद ववतुः ववतुः यत्वाभ्यासलोपो न भविष्यतः नशसदतवादिगुणानाम् इति अस्माभिः पठितमेव अस्ति अस्तु ववदिथ ववदथुः ववद ववाद ववद ववदि ववदिम लिटि परस्मैपदपक्षे न लिटि आत्मनेपदपक्षे ववदे ववदाते ववदाते ववदिरे ववदिषे ववदाथे ववदिध्वे ववदे ववदिवहे ववदिमहे लुटि परस्मैपदपक्षे
वदिता वदितारो वदितारः वदितासि वदितास्थः वदितास्थ वदितास्मि वदितास्वः वदितास्मः आत्मनेपदपक्षे लुटि लुटि वदिता वदितारो वदितारः वदितासे वदितासाथे वदिताध्वे वदिताहे वदितास्वहे वदितास्महे लृटि परस्मैपदपक्षे वदिष्यति वदिष्यतः वदिष्यन्ति वदिष्यसि वदिष्यथः वदिष्यथः वदिष्यामि वदिष्यावः वदिष्यामः आत्मनेपदपक्षे वदिष्यते वदिष्येते वदिष्यन्ते वदिष्यसे वदिष्येथे वदिष्यध्वे वदिष्ये वदिष्यावहे वदिष्यामहे लुटि परस्मैपदपक्षे वदतु वदतात् वदतां वदन्तु वदतात् वदतं वदत वदानि वदाव वदामात्मनेपदपक्षे वदतां वदेतां वदन्तां वदस्व वदेथां वदध्वं वदै वदावहै वदामहै लङि परस्मैपदपक्षे अवदत् अवदताम् अवदन् अवदः अवदतम् अवदता अवदम् अवदाव अवदाम आत्मनेपदपक्षे अवदता अवदयताम् अवदन्ता अवदथाः अवदेथाम् अवदध्वम् अवदे अवदावहि अवदामहि विधिलिङ्गि परस्मैपदपक्षे वदेत् वदेतां वदेयुः वदेः वदेतं वदेत वदेयं वदेव वदेम आत्मनेपदपक्षे वदेता वदेयातां वदेरन् वदेथाः वदेयाथां वदेध्वं वदेय वदेवहि वदेमहि आश्रिलिङ्गि परस्मैपदपक्षे वद्यात् वद्यास्तां वद्यासुः वद्याः वद्यास्तं वद्यास्तवद्यासं वद्यासो वद्यास्म आत्मनेपदपक्षे वदिशीष्टवदिशीयास्तां वदिशीरन् वदिशीष्ठाः वदिशीयास्तां वदिशीड्वं वदिशीय वदिशीवहि वदिशीमहि लुङि परस्मैपदपक्षे अवादीत् अवादिष्टाम् अवादिषुः अवादीः अवादिष्टम् अवादिष्ट अवादिशम् अवादिष्व अवादिष्म आत्मनेपदपक्षे अवदिष्ट क्षन्तव्यः अतोह्लादेर्लघु इति पक्षे अवदिष्ट अवदिष्ट अवदिशा अवदिष्ट अवदिष्टाम् अवदिषुः नैव तत्र परस्मैपदपक्षे वदामि अदु अवादीत् अवादीत् अवदीत् अवादिष्टाम् अवदिष्टाम् अवादिषुः अवदिषुः अवादीः अवदीः अवादिष्टम् अवदिष्टम् दिष्ट अवदिष्ट अवादिशम् अवदिशम् अवादिष्व अवदिष्व अवादिष्म अवदिष्म इदानीम् आत्मनेपदपक्षे वदामि अवदिष्ट अवदिशाताम् अवदिशत अवदिष्ठाः अवदिशाथाम् अवदिष्ठम् अवदिशि अवदिष्वहि अवदिष्महि लृङि परस्मैपदपक्षे अवदिष्यत् अवदिष्यताम् अवदिष्यन् अवदिष्यः अवदिष्यतम् अवदिष्यत अवदिष्यम् अवदिष्याव अवदिष्याम आत्मनेपदपक्षे अवदिष्यत अवदिष्येताम् अवदिष्यन्त अवदिष्यथाः अवदिष्येथाम् अवदिष्यध्वम् अवदिष्ये अवदिष्यावहि अवदिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे धातुः भवति वच परिभाषणार्थकः अयं धातुः भवति समीचीनं मूले वाचयति वचति वक्ता अवाक्षीत् इत्यादीनि रूपाणि दत्तानि सन्ति व्याख्यातः कथयति अवाक्षीत् इति इत्यत्र कथयति अस्यति वक्तिख्यातिभ्योम् इति लुकानिर्देशादङ्नेति भावः वचि स्वपीयजादिनाङ्किति इति सम्प्रसारणम् उच्यात् इत्यादृशीयाः नैव आदृशीयाः मूले तु इतोपि अवशिष्टाः वर्तन्ते नाम मध्यस्थाः एतेन व्याख्यात्रा न स्पृष्टाः साक्षादुक्तम् इत्यादृशीयाः अस्तु वस्तुतः अस्माभिः तु अन्येपि सर्वेपि धातवः वक्तव्याः एव सन्ति आदृशीय समाप्तौ तु धृषप्रसहने इति धातौ भविष्यति अस्तु भवतु नाम वचधातोः णीचि तत्र उपधः वृद्धौ च वाचि इति धातुः सिद्धः भवति अस्य लटि परस्मैपदपक्षे वाचयति वाचयतः वाचयन्ति वाचयसि वाचयथः वाचयथः वाचयामि वाचयावः वाचयामः आत्मनेपदपक्षे वाचयते वाचयेते वाचयन्ते वाचयसे वाचयेथे वाचयध्वे वाचये वाचयावहे वाचयामहे इति इमानि रूपाणि भवन्ति लिटि परस्मैपदपक्षे वाचयाञ्चकार वाचयाञ्चक्रतुः वाचयाञ्चक्रुः वाचयाञ्चकर्थ वाचयाञ्चक्रतुः वाचयाञ्चक्र वाचयाञ्चकार वाचयाञ्चक्र वाचयाञ्चक्रुव वाचयाञ्चकृम ततः भुविलिटि वाचयां बभूव वाचयां बभूवतुः वाचयां बभूवुः वाचयां बभूविथ वाचयां बभूवथुः वाचयां बभूव वाचयां बभूव वाचयां बभूविव वाचयां बभूविम असिलिटि वाचयामास वाचयामासतुः वाचयामासुः वाचयामासिथ वाचयामासथुः वाचयामास वाचयामास वाचयामासिव वाचयामासिम ततः आत्मनेपदपक्षे वाचयाञ्चक्रे वाचयाञ्चक्राते वाचयाञ्चक्रिरे वाचयाञ्चकृषे वाचयाञ्चक्राथे वाचयाञ्चकृड्वे वाचयाञ्चक्रे वाचयाञ्चकृवहे वाचयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे
वाचयिता वाचयितारो वाचयितारः वाचयितासि वाचयितास्थः वाचयितास्थः वाचयितास्मि वाचयितास्वः वाचयितास्मः आत्मनेपदपक्षे वाचयिता वाचयितारो वाचयितारः वाचयितासे वाचयितासाथे वाचयिताद्भे वाचयिताहे वाचयितास्वहे वाचयितास्महे लृटि परस्मैपदपक्षे वाचयिष्यति वाचयिष्यतः वाचयिष्यन्ति वाचयिष्यसि वाचयिष्यथः वाचयिष्यथ वाचयिष्यामि वाचयिष्यावः वाचयिष्यामः आत्मनेपदपक्षे वाचयिष्यते वाचयिष्येते वाचयिष्यन्ते वाचयिष्यसे वाचयिष्येथे वाचयिष्यद्वे वाचयिष्ये वाचयिष्यावहे वाचयिष्यामहे लोटि परस्मैपदपक्षे वाचयतु वाचयतात् वाचयतां वाचयन्तु वाचय वाचयतात् वाचयतं वाचयत वाचयानि वाचयाव वाचयाम आत्मनेपदपक्षे वाचयतां वाचयेतां वाचयन्तां वाचयस्व वाचयेथां वाचयध्वं वाचयै वाचयावहै वाचयामहै ततः लङि परस्मैपदपक्षे अवाचयत् अवाचयताम् अवाचयन् अवाचयः अवाचयतम् अवाचयत अवाचयम् अवाचयाव अवाचयाम आत्मनेपदपक्षे अवाचयता अवाचयेताम् अवाचयन्त अवाचयथाः अवाचयेथाम् अवाचयध्वम् अवाचये अवाचयावहि अवाचयामहि विधिलिङ्गि परस्मैपदपक्षे वाचयेत् वाचयेतां वाचयेयुः वाचयेः वाचयेतं वाचयेत वाचयेयं वाचयेव वाचयेम आत्मनेपदपक्षे वाचयेत वाचयेयातां वाचयेरन् वाचयेथाः वाचयेयाथां वाचयेध्वं वाचयेय वाचयेवहि वाचयेमहि आश्रीलिङ्गे परस्मैपदपक्षे वाच्यात् वाच्यास्तां वाच्यासुः वाच्याः वाच्यास्तं वाच्यास्त वाच्यासं वाच्यास्व वाच्यास्म आत्मनेपदपक्षे वाचयीशीष्ट वाचयीषीयास्तां वाचयीषीरन् वाचयीषीष्ठाः वाचयीषीयास्थां वाचयीषीढ्वं वाचयीषीय वाचयीषीवहि वाचयीषीमहि ततः लुङि परस्मैपदपक्षे अवीवचत् अवीवचताम् अवीवचन् अवीवचः अवीवचतम् अवीवचत अवीवचम् अवीवचाव अवीवचाम आत्मनेपदपक्षे अवीवचत अवीवचेताम् अवीवचन्त अवीवचथाः अवीवचेथाम् अवीवचध्वम् अवीवचे अवीवचावहि अवीवचामहि ततः लृङि परस्मैपदपक्षे अवाचयिष्यत् अवाचयिष्यताम् अवाचयिष्यन् अवाचयिष्यः अवाचयिष्यतम् अवाचयिष्यत अवाचयिष्यम् अवाचयिष्याव अवाचयिष्याम आत्मनेपदपक्षे अवाचयिष्यत अवाचयिष्येताम् अवाचयिष्यन्त अवाचयिष्यथाः अवाचयिष्येथाम् अवाचयिष्यध्वम् अवाचयिष्ये अवाचयिष्यावहि अवाचयिष्यामहि ततः निजभावपक्षे लटि वचति वचतः वचन्ति वचसि वचथः वचथ वचामि वचावः वचामः लिटि तु तत्र व्याख्यात्र उक्तमेव खलु नाम तत्र वचि स्वपि यजादिनाङ्किति इति अस्तु अस्तु तत् आशीलिङ्गे अपि भविष्यति प्रकृते अपि अस्त्येव भवतु किं सम्प्रसारणं लिट्यभ्यासस्य उभयेषाम् अपि च वचि स्वपि यजादिनाङ्किति इति भावः अस्तु उवाच ऊचतुः ऊचुः उवचितः उवक्थ मध्यमपुरुषे इडुविकल्पः भारद्वाजनियमादि पुरस्कृत्य अस्तु ऊचथुः ऊच क्षन्तव्यः उवाच उवच ऊचिव ऊचिम एवं खलु ततः आम् लुटि वक्ता वक्तारो वक्तारः वक्तासि वक्तास्थः वक्तास्थ वक्तास्मि वक्तास्वः वक्तास्मः लृटि वक्षति वक्षतः वक्षन्ति वक्षसि वक्षथः वक्षथ वक्ष्यामि वक्ष्यावः वक्ष्यामः लोटि वचतु वचतात् वचतां वचन्तु वच वचतात् वचतं वचत वचानि वचाव वचाम लङि अवचत् अवचताम् अवचन् अवचः अवचतम् अवचत अवचम् अवचाव अवचाम विधिलिङ्गि वचेत् वचेतां वचेयुः वचेह वचेतं वचेत वचेयं वचेव वचेम आशीलिङ्गि उच्चात् उच्चास्ताम् उच्चासुः उच्चाः उच्चास्तम् उच्चास्त उच्चासम् उच्चास्व उच्चास्म लुङि अवाक्षीत् तत्र उक्तमेव खलु व्याख्यात्र नाम तत्र अस्य व्यक्तिघातिभ्योम् इति लुकानिर्देशात् अङ्नेति भावः अस्तु अवाक्षीत् अवाष्टाम् अवाक्षुः अवाक्षीः अवाष्टम् अवाष्ट अवाक्षम् अवाक्ष्व अवाक्ष्म ततः लृङि अवक्षत् अवक्षताम् अवक्षन् अवक्षः अवक्षतम् अवक्षत अवक्ष्यम् अवक्ष्याव अवक्ष्याम इति इमानि रूपाणि अस्य धातोः भवन्ति अग्रे धातुः वर्तते मानपूजायाम् इति पूजार्थकः धातुः तत्र मानयति मानति इति रूपद्वयं दत्तमस्ति मानिता इति लुटि निजभावपक्षे अपि रूपं दत्तमस्ति
मानति इत्यपि निजभावपक्षे एव अग्रे कथयति विचारणे तु भौवादिको नित्यसन्नन्तः इति। नाम तत्र मान् बधदांशान्भ्यो दीर्घश्चाभ्यासस्य इति पठितं खलु। स्तम्भे तु मानयते इति कथयति। इत्याकुस्मीयाः कथमत्र मध्ये आगत्य आकुस्मीयाः इत्युच्यते? मन्यते इति दिवादौ, मनुते इति तनादौ च अस्तु, परन्तु अत्र मध्ये आगत्य इत्याकुस्मीयाः इति यदुच्यते तन्न युज्यते खलु। कथमेवमुच्यते? पाठभेदः एकवारं द्रष्टव्यः स्यात्। क्षणमेकं पाठभेदः अवलोक्यमानः अस्ति। स्तम्भयतेः मानयते इत्याकुस्मीयाः, स्तम्भे तु मानयते इत्याकुस्मीयाः इति पाठभेदः अस्ति। परन्तु किं स्वारस्यम् इति द्रष्टव्यं। स्तम्भे तु मानयते इत्याकुस्मीयाः, आकुस्मीयाः तु पूर्वमेव खलु सम्पन्नाः भवन्ति, अस्माभिः पठिताः खलु। कुस्म इति, कुस्म इति कुस्मयतः कुस्मयन्ति इत्यादयः तत्र धातवः अपि पठिताः खलु। न अस्य अर्थः भिन्नः अत्र विवक्षितः अस्ति। पश्यन्तु किमुक्तं, विचारणे तु भादौ नित्यसन्नान्तः इत्युक्तं खलु। मीमांसते मीमांस्यते इत्यादीनि रूपाणि तस्य भवति। स्तम्भे तु मानयते इत्याकुस्मीयाः, अर्थात् अस्य अर्थः नाम स्तम्भार्थे तु मानयते इति, अत्र पूर्णविरामः नापेक्षितः, अतः भ्रमः जायते। मानयते इति आकुस्मीयाः एवं स्यात् वा? नाम चुरादि, नाम स्तम्भनार्थे चुरादिगणे आकुस्मीयगणे, नाम चुरादिगणे अन्तर्भवति यः आकुस्मीयगणः, तस्मिन् अर्थे अयं धातुः तत्र पठितः वर्तते इति भावः। तर्हि तथा चेत् आकुस्मीयाः इति बहुवचनप्रयोगः युज्यते वा इत्यपि प्रकृते जिज्ञासा उत्पन्ना भवति खलु। अथवा इत्याकुस्मीयः इति वा वक्तव्यं। स्तम्भे तु मानयते इति आकुस्मीयः इति वा वक्तव्यम् इति मम भाति। अपि च पूर्णविरामः अत्र नापेक्षितः इत्यपि अत्र अवधानं कुर्वन्तु भवन्तः कृपया इति अहं चिन्तयामि। अपि च अत्र पादटिप्पणौ अपि लिख्यते। यतोहि आकुस्मीयाः इति कथने अभिप्रायः कः स्यात्, अथवा नाम तत्र विचारणे भौवादिकः नित्यसन्नन्तः स्तम्भे तु मानयते, नाम मानयते इति भवति इति आकुस्मीयाः इति अत्र किञ्चित् एकवचनत्वेन निर्वाहः भवेत् वा इति भाति। आकुस्मीयः इति एकत्वमेव अत्र प्रयोक्तव्यमिति अहं चिन्तयामि। अपि च पूर्णविरामः तु अपसारणीयः, तेन भ्रमः जायते इति। स्तम्भार्थे तु मानयते इति आकुस्मीयः इति कथयति। अग्रे कथयति मन्यते इति दिवादौ, मन्नुते इति तनादौ च अस्तु। नाम तत्र अयं धातुः पठ्यते इत्युक्तं तावदेव। अस्तु, वयं तु रूपाणि अधुना वदामः। अस्तु, णिचि मानि इति धातुः अयं सम्पन्नः भवति। अस्य लटिपरस्मैपदपक्षे मानयति, मानयतः, मानयन्ति, मानयसि, मानयथः, मानयथ, मानयामि, मानयावः, मानयामः आत्मनेपदपक्षे मानयते, मानयेते, मानयन्ते, मानयसे, मानयेथे, मानयध्वे, मानये, मानयावहे, मानयामहे। लिटि मानयाञ्चकार, मानयाञ्चक्रतुः, मानयाञ्चक्रुः, मानयाञ्चकर्थ, मानयाञ्चक्रतुः, मानयाञ्चक्र, मानयाञ्चकार, मानयाञ्चकर, मानयाञ्चकृभ, मानयाञ्चकृम। भुवि लिटि
मानयां बभूव मानयां बभूवतुः मानयां बभूवुः मानयां बभूविथ मानयां बभूवथुः मानयां बभूव मानयां बभूव मानयां बभूविव मानयां बभूविम असिलिटि मानयामास मानयामासतुः मानयामासुः मानयामासिथ मानयामासथुः मानयामास मानयामास मानयामासिव मानयामासिम आत्मनेपदपक्षे मानयाञ्चक्रे मानयाञ्चक्राते मानयाञ्चक्रिरे मानयाञ्चकृषे मानयाञ्चक्राथे मानयाञ्चक्रिढ्वे मानयाञ्चक्रे मानयाञ्चक्रिवहे मानयाञ्चक्रिमहे लुटिपरस्मैपदपक्षे मानयिता मानयितारो मानयितारः मानयितासि मानयितास्थः मानयितास्थ मानयितास्मि मानयितास्वः मानयितास्मः आत्मनेपदपक्षे मानयिता मानयितारो मानयितारः मानयितासे मानयितासाथे मानयिताद्वे मानयिताहे मानयितास्वहे मानयितास्महे ततः लृटिपरस्मैपदपक्षे मानयिष्यति मानयिष्यतः मानयिष्यन्ति मानयिष्यसि मानयिष्यथः मानयिष्यथ मानयिष्यामि मानयिष्यावः मानयिष्यामः आत्मनेपदपक्षे मानयिष्यते मानयिष्येते मानयिष्यन्ते मानयिष्यसे मानयिष्येथे मानयिष्यद्वे मानयिष्ये मानयिष्यावहे मानयिष्यामहे ततः लोटिपरस्मैपदपक्षे मानयतु मानयतात् मानयतां मानयन्तु मानय मानयतात् मानयतं मानयत मानयानि मानयाव मानयाम आत्मनेपदपक्षे मानयतां मानयेतां मानयन्तां मानयस्व मानयेथां मानयध्वं मानयै मानयावहै मानयामहे ततः लङिपरस्मैपदपक्षे अमानयत् अमानयताम् अमानयन् अमानयः अमानयतम् अमानयत अमानयम् अमानयाव अमानयम् अमानयाम आत्मनेपदपक्षे अमानयत अमानयेताम् अमानयन्त अमानयथाः अमानयेथाम् अमानयध्वम् अमानये अमानयावहि अमानयामहि ततः विद्लिङ्गिपरस्मैपदपक्षे मानयेत् मानयेतां मानयेयुः मानयेह मानयेतं मानयेत मानयेयं मानयेव मानयेम आत्मनेपदपक्षे मानयेत मानयेयातां मानयेरन् मानयेथाः मानयेयाथां मानयेध्वं मानयेय मानयेवहि मानयेमहि ततः आर्षलिङ्गिपरस्मैपदपक्षे मान्यात् मान्यास्तां मान्यासुः मान्याः मान्यास्तं मान्यास्त मान्यासं मान्यास्व मान्यास्म आत्मनेपदपक्षे मानयीषीष्टमानयीषीयास्तां मानयीषीरन् मानयीषीष्ठाः मानयीषीयास्तां मानयीषीढ्वं मानयीषीय मानयीषीवहि मानयीषीमहि ततः लुङिपरस्मैपदपक्षे अमीमनत् अमीमनताम् अमीमनन् अमीमनः अमीमनतम् अमीमनत अमीमनम् अमीमनाव अमीमनम आत्मनेपदपक्षे अमीमनत अमीमनेताम् अमीमनन्त अमीमनथाः अमीमनेथाम् अमीमनध्वम् अमीमने अमीमनावहि अमीमनामहि ततः लृङिपरस्मैपदपक्षे भवति अमानयिष्यत् अमानयिष्यताम् अमानयिष्यन् अमानयिष्यः अमानयिष्यतम् अमानयिष्यत अमानयिष्यम् अमानयिष्याव अमानयिष्याम आत्मनेपदपक्षे अमानयिष्यत अमानयिष्येताम् अमानयिष्यन्त अमानयिष्यथाः अमानयिष्येथाम् अमानयिष्यध्वम् अमानयिष्ये अमानयिष्यावहि अमानयिष्यामहि निजभावपक्षे तत्र आम् लटि मानति मानतः मानन्ति मानसि मानथः मानथ मानामि मानावः मानामः लिटि ममान ममानतुः ममानुः ममानिथ ममानथुः ममान ममान ममानिव ममानिम लुटि मानिता मानितारो मानितारः मानितासि मानितास्थः मानितास्थ मानितास्मि मानितास्वः मानितास्मः लृटि मानिष्यति मानिष्यतः मानिष्यन्ति मानिष्यसि मानिष्यथः मानिष्यथ मानिष्यामि मानिष्यावः मानिष्यामः लोटि मानतु मानतात् मानतां मानन्तु मानमानतात् मानतं मानत मानानि मानाव मानाम लङि अमानत् अमानताम् अमानन् अमानः अमानतम् अमानत अमाना अमानम् अमानाव अमानाम विधिलिङ्गि मानेत् मानेतां मानेयुः मानेः मानेतं मानेत मानेयं मानेव मानेव आशीलिङ्गि मान्यात् मान्यास्तां मान्यासुः मान्याः मान्यास्तं मान्यास्त मान्यासं मान्यास्व मान्यास्म लुङि अमानीत् अमानिष्टाम् अमानिषुः अमानीः अमानिष्टम् अमानिष्ट अमानिषम् अमानिष्व अमानिष्म लृङि अमानिष्यत् अमानिष्यताम् अमानिष्यन् अमानिष्यः अमानिष्यतम् अमानिष्यत अमानिष्यम् अमानिष्याव अमानिष्याम ततः अग्रे धातुः भवति भूप्राप्तौ आत्मनेपदी इति कथयति भूप्राप्तौ इति इत्युच्यते आत्मनेपदी एषः वर्तते तर्हि धातुपाठे एव नाम आत्मनेपदनिर्देशकारणात् अत्र णिचश्च अथवा आध्रिषि
एवं णिचश्च इत्यस्य प्रवृत्तिः न भवति इति चिन्तनीयम् एवं खलु। तदेव कथयन् अस्ति अग्रे भावयते भवते कथयति णिच् संनियोगेनैव आत्मनेपदमित्येके तथा चेत् भवति इत्यपि भवति इति भावः। अस्तु रूपाणि वदामः आत्मनेपदे एव भवन्ति इति तु अस्ति नाम णिचश्च इत्यस्य प्रवृत्तिः अत्र नास्ति नित्यात्मनेपदत्वम् इति भावः। अस्तु लिटि क्षन्तव्यः लटि भावयते भावयते भावयन्ते भावयसे भावयेथे भावयध्वे भावये भावयावहे भावयामहे लिटि भावयान् चक्रे भावयान् चक्राते भावयान् चक्रिरे भावयान् चक्रुषे भावयान् चक्राथे भावयान् चक्रिढ्वे भावयान् चक्रे भावयान् चक्रिभे भावयान् चक्रिमे चक्रिवहे भावयान् चक्रिमहे। भुवः अनुप्रयोगे तु आत्मनेपदत्वमेव स्यात् एवं खलु। अतः भावयां बभूव भावयां बभूवतुः भावयां बभूवुः भावयां बभूविथ भावयां बभूवथुः भावयां बभूव भावयां बभूव भावयां बभूविव भावयां बभूविम। असः अनुप्रयोगे अपि परस्मैपदत्वमेव क्षन्तव्यः भुवः अनुप्रयोगे परस्मैपदत्वम् असः अनुप्रयोगे अपि परस्मैपदत्वमेव। अस्तु भावयामास भावयामासतुः भावयामासुः भावयामासिथ भावयामासथुः भावयामास भावयामास भावयामासिव भावयामासिम लुटि भावयिता भावयितारो भावयितारः भावयितासे भावयितासाथे भावयिताद्वे भावयिताहे भावयितास्वहे भावयितास्महे लृटि भावयिष्यते भावयिष्येते भावयिष्यन्ते भावयिष्यसे भावयिष्येथे भावयिष्यद्वे भावयिष्ये भावयिष्यावहे भावयिष्यामहे एवं खलु। सकर्मकः प्राप्त्यर्थे वर्तते इति स्मर्तव्यम्। अस्तु लोटि भावयतां भावयतां भावयन्तां भावयस्व भावयेथां भावयध्वं भावयै भावयावहै भावयामहै लङि अभावयता अभावयेताम् अभावयन्त अभावयथाः अभावयेथाम् अभावयध्वम् अभावये अभावयावहि अभावयामहि विधिलिङि भावयेता भावयेयातां भावयेरन् भावयेथाः भावयेयाथां भावयेध्वं भावयेया भावयेवहि भावयेमहि आशिलिङि भावयीशीष्ठ भावयीशीयास्तां भावयीशीरन् भावयीशीष्ठाः भावयीशीयास्थां भावयीशीढ्वं भावयीशीय भावयीशीवहि भावयीशीय भावयीशीवहि भावयीशीमहि लुङि अभिभवता अभिभवेताम् अभिभवन्त अभिभवथाः अभिभवेथाम् अभिभवध्वम् अभिभवे अभिभवावहि अभिभवामहि लृङि अभावयिष्यत अभावयिष्येताम् अभावयिष्यन्त अभावयिष्यथाः अभावयिष्येथाम् अभावयिष्यध्वम् अभावयिष्ये अभावयिष्यावहि अभावयिष्यामहि इति रूपाणि भवन्ति। ततः निजभावपक्षे आत्मनेपदे अत्र रूपाणि भवते भवेते भवन्ते भवसे भवेथे भवद्भे भवे भवावहे भवामहे सम्यक्। लिटि बभूवे बभूवाते बभूविरे बभूविषे बभूवाते बभूविद्वे बभूवे बभूवा बभूवे बभूविवहे बभूविमहे सम्यक्। ततः लुटि भविता भवितारो भवितारः भवितासि भवितास्थः भवितास्थः नैव भवितासे भवितासाथे भविताद्वे भविताहे भवितास्वहे भवितास्महे लृटि भविष्यते भविष्येते भविष्यन्ते भविष्यसे भविष्येथे भविष्यद्वे भविष्ये भविष्यावहे भविष्यामहे लोटि भवतां भवेतां भवन्तां भवस्व भवेथां भवध्वं भवै भवावहै भवामहै लङि अभवता अभवेताम् अभवन्त अभवथाः अभवेथाम् अभवध्वम् अभवै नैव अभवे अभवावहि अभवामहि विधिनि भवेत भवेयातां भवेरन् भवेथाः भवेयाथां भवेध्वं भवेय भवेवहि भवेमहि आशीर्लिङि भविशीष्ट भविषीयास्तां भविषीरन् भविशीष्ठाः भविषीयास्थां भविषीढ्वं भविषीय भविषीवहि भविषीमहि लुङि अभविष्ट अभविषाताम् अभविषत अभविष्ठाः अभविषाथाम् अभविड्ध्वम् अभविषि अभविष्वहि अभविष्महि लृङि अभविष्यत अभविष्येताम् अभविष्यन्त अभविष्यथाः अभविष्येथाम् अभविष्यध्वम् अभविष्ये अभविष्यावहि अभविष्यामहि। ततः लिटि परस्मैपद क्षन्तव्यः येषां मते मूले उक्तं खलु णिच संनियोगेनैव आत्मनेपदमित्येके अन्यथा न अन्यथा परस्मैपदत्वमेव तथा तेषां मते परस्मैपदरूपाणि णिजभावपक्षे लटि भवति भवतः भवन्ति भवसि भवतः भवतः भवामि भवावः भवामः लिटि बभूव बभूवतुः बभूवतुः क्षन्तव्यः बभूव बभूवतुः बभूवुः बभूविथ बभूवथुः बभूव बभूव बभूविव बभूविम
लुटि भविता भवितारो भवितारः भवितासि भवितास्थः भवितास्थ भवितास्मे भवितास्वः भवितास्मः लृटि भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथः भविष्यामि भविष्यावः भविष्यामः लोटि भवतु भवतात् भवतां भवन्तु भव भवतात् भवतं भवत भवानि भवाव भवाम लङि अभवत् अभवताम् अभवन् अभवः अभवतम् अभवत अभवम् अभवाव अभवाम विध्नि भवेद् भवेतां भवेयुः भवेः भवेतं भवेता भवेयं भवेव भवेम आशिलिङि भूयात् भूयास्तां भूयासुः भूयाः भूयास्तं भूयास्त लुङि भुवौ ग्लुङ् लिटोः नैव गातिस्थाहुवाबुभ्यः सिजःफरस्मै पदेषु इति स्मृतम् अभूत् अभूताम् अभूः अभूत् अभूत् अभूताम् अभूवन् अभूः अभूतम् अभूत अभूवम् अभूम अभूव अभूम लृङि अभविष्यत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्यतम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम इत्येवं पुनः भूधातोः रूपाणि उक्तानि अभूवन् समानानि एव अर्थभेदस्तु भवति अस्तु ततः अग्रे धातुः वर्तते गर्हविनिन्दने नाम निन्दा अर्थः एव भवति विनिन्दनमपि विशेषेण निन्दनं विनिन्दनम् अत्रापि तदेव णिच् पक्षे णिजभावपक्षे च रूपाणि वक्तव्यानि सन्ति तत्र णिचि गर्हि इति धातुः सिद्धः भवति तत्र लटि परस्मैपदपक्षे गरहयति गरहयतः गरहयन्ति गरहयसि गरहयथः गरहयथ गरहयामि गरहयावः गरहयाम आत्मनेपदपक्षे गरहयते गरहयेते गरहयन्ते गरहयसे गरहयेथे गरहयध्वे गरहये गरहयावहे गरहयामहे लिटि परस्मैपदपक्षे गरहयाञ्चकार गरहयाञ्चक्रतुः गरहयाञ्चक्रुः गरहयाञ्चकर्थ गरहयाञ्चक्रतुः गरहयाञ्चक्र गरहयाञ्चकार गरहयाञ्चक्र गरहयाञ्चकृव गरहयाञ्चकृम भुविलिटि गरहयां बभूव गरहयां बभूवतुः गरहयां बभूवुः गरहयां बभूविथ गरहयां बभूवथुः गरहयां बभूव गरहयां बभूव गरहयां बभूविव गरहयां बभूविम असिलिटि गर्भयामास क्षन्तव्यः गरहयामास गरहयामासतुः गरहयामासुः गरहयामासिथ गरहयामासथुः गरहयामास गरहयामास गरहयामासिव गरहयामासिम ततः आत्मनेपदपक्षे लिटि गरहयाञ्चक्रे गरहयाञ्चक्राते गरहयाञ्चक्रिरे गरहयाञ्चकृषे गरहयाञ्चक्राथे गरहयाञ्चकृड्वे गरहयाञ्चक्रे गरहयाञ्चकृवहे गरहयाञ्चकृमहे लुटि परस्मैपदपक्षे गरहयिता गरहयितारो गरहयितारः गरहयितासि गरहयितास्थः गरहयितास्थ गरहयितास्मि गरहयितास्वः गरहयितास्मः आत्मनेपदपक्षे गरहयिता गरहयितारो गरहयितारः गरहयितासे गरहयितासाथे गरहयिताध्वे गरहयिताहे गरहयितास्वहे गरहयितास्महे लृटि परस्मैपदपक्षे गरहयिष्यति गरहयिष्यन् गरहयिष्यतः गरहयिष्यन्ति गरहयिष्यसि गरहयिष्यथः गरहयिष्यथ गरहयिष्यामि गरहयिष्यावः गरहयिष्यामः आत्मनेपदपक्षे गरहयिष्यते गरहयिष्येते गरहयिष्यन्ते गरहयिष्यसे गरहयिष्येथे गरहयिष्यध्वे गरहयिष्ये गरहयिष्यावहे गरहयिष्यामहे लोटि परस्मैपदपक्षे गरहयतु गरहयतात् गरहयतां गरहयन्तु गरहय गरहयतात् गरहयतं गरहयत गरहयाणि गरहयाव गरहयाम आत्मनेपदपक्षे गरहयतां गरहयेतां गरहयन्तां गरहयस्व गरहयेथां गरहयध्वं गरहयै गरहयावहै गरहयामहै लङि परस्मैपदपक्षे अगर्हयत् अगर्हयताम् अगर्हयन् अगर्हयः अगर्हयतम् अगर्हयत अगर्हयम् अगर्हयाव अगर्हयाम आत्मनेपदपक्षे अगर्हयत अगर्हयेताम् अगर्हयन्त अगर्हयथाः अगर्हयेथाम् अगर्हयध्वम् अगर्हये अगर्हयावहि अगर्हयामहि विधिनिः परस्मैपदपक्षे गरहयेत गरहयेतां गरहयेयुः गरहयेः गरहयेतं गरहयेत गरहयेयं गरहयेव गरहयेम आत्मनेपदपक्षे गरहयेत गरहयेयातां गरहयेरन् गरहयेथाः गरहयेयाथां गरहयेध्वं गरहयेय गरहयेवहि गरहयेमहि आशीर्लिङ्ग आरभ्य रूपाणि अग्रिमे पाठे वदिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्य चुरादिप्रकरणस्य अस्माकं क्रमे एषः 40 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।